अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा। देवी नारायणीयं दशकं 20 देवकीपुत्रवधम्। अथोरुपुण्ये मथुरापुरे तु विभूषिते मौक्तिकमालिकाभिः श्रीदेवकी शौरिविवाहरङ्गे सर्वैश्रुतं व्योमवचस्फुटार्थम्। अवेहि भो देवकनन्दनायाः सुतोष्टमः कंस तवान्तकः स्यात् श्रुत्वेति तां हन्तुमसिं ददानः कंसो निरुद्धो वसुदेवमुख्यैः। अथाह शौरिः शृणु कंसपुत्रान् ददामि ते स्याशपथं करोमि एतद्वचो मे व्यभिचर्यते चेन् मत्पूर्वजाता नरके पतन्तु। श्रद्धाय शौरेर्वचनं प्रशान्तः तां देवकीं भोजपतिर्मुमोच सर्वे चतुष्टा यदवो नगर्यां तौ दम्पती चोषतुरात्तमोदम्। काले सती पुत्रमसूततातः कंसाय निःशङ्कमदात्सुतं स्वं हन्तानमेयं शिशुरित्युदीर्य तं प्रत्यदाद्भोजपतिश्च तस्मै। अथाशुभूभारविनाशनाख्यत्वन्नाटकप्रेक्षणकौतुकेन श्रीनारदः सर्वविदेत्य कंसम् अदृश्यहासं सकलं जगाद। त्वं भूपदैत्यः खलु कालनेमेर्जगत्प्रसिद्धो हरिणा हतश्च ततोऽत्र जातोऽसि सुराहरिश्च त्वां हन्तुमिच्छन्त्यधुनापि शत्रुम्। देवास्तदर्थं नररूपिणोऽत्र व्रजे च जाता वसुदेवमुख्याः नन्दादयश्च 13 इमेन विसृम्भणीया न च बान्धवास्ते। त्वं व्योमवाणीं स्मर देवकस्य पुत्र्याः सुतेष्वष्टमताङ्गतः सन् स त्वां निहन्ता हरिरेव शत्रुः अल्पोऽपि नोपेक्ष्य इतीर्यते हि। सर्वात्मजानां नृपमेलने स्याः सर्वेष्टमास्यु प्रथमे च सर्वे मायाविनं विद्धि हरिं सदेति गतौ मुनो क्रोधमियाय कंसः स देवकी सूनुमरं जघान कारागृहे तां पतिमप्यबध्नात् तयोः सुतान् 6 खलु जातमात्रान् हत्वा कृतं स्वं हितमेव मेने। कायेन वाचा मनसेन्द्रियैर्वा मा जातु पापं करवाणि देवी ममास्तु सत्कर्म रतिः प्रियस्ते भवानि भक्तं कुरु मां नमस्ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोस्तुते। जय आदिपराशक्ति की जय।